ఓం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే ఓం నారాయణాయ స్వాహ ఓం మాధవాయ స్వాహ ఓం గోవింద ఓం శ్రీకేశవాయ ఓం నారాయణ మాధవాయ నమ గోహ ఓం శ్రీ పార్వతీ పరమేశ్వర దేవతాభ్యో నమః ఉత్తిష్టంతు పద్మసాచాహ్యే దేవోః ఓం భవః ఓం శవః ఓం మహః ఓం జనః ఓం తపగంగం సత్యం తత్సవదరవరే అందరమానేన శ్రీ క్రోధినామ సంవత్సరే దక్షిణాయనే వర్ష ఋతు శ్రావణమాసే కృష్ణపక్షే చతుర్దశమ్యాం భానువాసరే శుభనక్షత్రే సువర్ణశుభయోగే एवं गुण विशेषण विशिष्टायां श्रीमान श्री परमशिवगोत्रस्य आदिमध्यांतरस्य अखिलांडकोटि ब्रह्मांड नायकस्य श्री पार्वती परमेश्वर देवताभ्य नमः भक्तानां मास शिवरात्रि पर्वदिन रुद्राभिषेक पूजां करिष्यमानः भक्तानां गोत्रनामः यजमानस्य श्रीमान श्री भारद्वाज गोत्रस्य सच्चन्नारायणं धर्मति समेत शारदीनां देश श्रीजानां देश वरलक्ष्मीनां देश सह कुटुम्बस्य नागलगोत्रस्य अप्परानां देशस्य नागलगोत्र धैर्य विजय अभय आयुर् धर्मादिकाम्य मोक्ष यदुरबलपुरुषा सिच्चतं श्री पार्वती परमेश्वर देवता अनुग्रह सिच्चतं ततंग कलशाराधनं करिष्ये समाश्रित मूले तत्र स्थित ब्रह्मवज्य मातृगणा श्रुत कुक्षौ सागर सर्वे सप्तद्वीप वसुंधर ऋग्वेद यजुर्वेद देवम् आत्मानां पूजा द्रव्याणि च सम्प्रोक्ष्य पत्रपवित्रो वा सर्वावसंगतो यस्मरे कलाभ्यां चूडालंकृत शशिकलाभ्यां निजतपबलाभ्यां भक्तेषु प्रकटितबलाभ्यां भवत मे शिवाभ्यां स्तोकत्रिभुवन शिवाभ्यां हृदपुनर्भवाभ्यां आनन्दस्फुरदन भवाभ्यां नतिर्यं शिवशक्त्या परमेश्वर देवताभ्यं नमः ध्यायामि ध्यानं समर्पयामि काञ्चीदामाकरकलपकुम्भस्तननदा परीक्षीणा मध्ये प्रणतसरश्चन्द्रवदना धनुर्बाणा भाषां शृणुविददाना करतले पुरस्तादास्तां नः वरमद्रोः वृषिकाः श्री पार्वती परमेश्वर देवताभ्यं नमः आवाहयामि आवाहनं समर्पयामि नित्यायुर्णात्मने प्रचिते कात्यायिनी श्री पार्वती परमेश्वर देवताभ्य मनवृत्तगजता स्वर्ण सिंहासन समर्पयामि एतावहन सुदो समर्पयामि यत्पुरुषन विजाः देवा यज्ञमतन्वतां वसन्तो अस्यासीदाद्यं ग्रेष्म शुद्धोदक स्नानं समर्पयामि स्नापयामि हरिः ओं गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमस्रमस्तमं च अघोर ऋषिः अनुष्टुप् छन्दः शङ्कर्षणमूर्तिस्वरूपो योऽसावेचाग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः मयो भवे च दर्शपूर्णमासात्मने दर्जनेभ्यां तपोवन ब्रह्माण्डमाविस्फुर ज्योतिष्पाटकलिङ्गमौलविलसत्पूर्णेन्दवान् प्रकटबान प्रेयच्छन्तु सौख्यम् ओं नमो भगवते रुद्राय ओं नमः शिवे नमः नमस्ते यस्तु तन्मने बाहुभ्यां तते नमः यादशिष्यपतमा शिवं बभूवते धनुः तामसि यदान सर्वमियक्षगं शमनाशत् अद्यवोचयन् सर्वास यातु धान्यः असव्यस्तां रातो भगवोपः अवतच्च धनुसहस्राक्ष सते महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय चैर्घोषाय कन्दरते पद्धेनां पते नमो नमः वानां पते नमः वानाय निव्याधिना अव्याधिनेनानां पते नमो नमः ककुबाय शङ्गिणे स्तेनानां चिमभ्योदन् वानिभ्यश्च नमो नमः अदन्वनिभ्यश्च नमः सोमाय च रुद्राय च नमस्तापे अन्तःस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां महाभेर्मरोम येषां किञ्चन ममत् या ते रुद्र शिवातनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृडजेवशे रुद्रस्य हेतुर्वृद्धर्मदे अस्मिन् हद्यनविन्दरक्षे भवाधि नीलग्रीवासिति कण्ठा सर्वा अधः क्षमाचर प्राचिद्दश दक्षिणादश प्रीतिशीतों त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारको वन्दनान् मृच्छ मृक्षीयमामृतात् शान्ति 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 दोषमेव बद्धन्तु वाङ्गिरः धूम्यै भाजेभिरागतं वाजस्तमे प्रसवस्तमे प्रहितस्तमे प्रतिष्ठस्तमे दीर्तिस्तमे कृतदक्षस्तमे बलञ्चमे ओजस्तमे सहस्तमे आयुश्चमे जराचमे आत्मा च मे तनुश्चमे शर्म च मे भर्म च मे गिना च मे सानचमे वृगशिञ्चमे शमे कल्मास्तमे गोधूमचमे बृहस्पतिश्चमे इन्द्रश्चमे मित्रश्चमे इन्द्र वर्णश्चमे इन्द्रश्चमे त्वष्टाचमे इन्द्रश्चमे दाताचमे इन्द्रश्चमे विष्णुश्चमे इन्द्रश्चमे सोमनश्चमे प्रवाचमे दशवणेचमे द्रोणकलशश्चमे वायुव्यानचमे भूताब्रत्रयो दर्शा बृहद्रदंचमे यज्ञेन कल्पतां गर्भाचमे वचातां भानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां स्तोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां व्याज्ञा यज्ञेन कल्पतां एकाचमे त्रिशश्चमे पञ्चचमे सप्तचमे नवचमे एकादशचमे त्रयोदशचमे पञ्चदशचमे सप्तदशचमे नवदशचमे जातवेदस्य सुनावमतो मरादीयतो निदाहति वेदः शनः परिषदसि दुर्गानि विश्वानावेव सिन्धुं दुरिताच्यग्निः तामग्निवर्णां तपसाज्ज्वलन्तीं वैरोचनीं कर्मफलेषु काय तनयाय संयोगस्तहोतानभ्यश्च तत्सि स्वाञ्चाग्ने तरवं पिप्रया स्वासमभ्यञ्च शोभगमाय च स्वालोके हमादयन्ताम् ओं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ओं तच्चं योरावृणीमहे गातुं यज्ञाय
गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदीः शं चतुष्पदी ओम शांति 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 हरि ओम परिशमस्तं वस्त्रयुग्मं समर्पयामि दिव्यतीर्थार्थं पुष्पं आभरणार्थं पुष्पं समर्पयामि गन्धद्भारां दर्शां नित्यपुष्टाय परमेश्वर देवताभ्यो नमः पादौ पूजयामि ओम श्री पार्वती परमेश्वर देवताभ्यो नमः झामिनी पूजयामि परमेश्वर देवताभ्यो नमः शिरः पूजयामि ओम भवाय देवाय नमः ओम सर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम पशुपते देवाय नमः समर्पयामि धूपमाग्रापयामि येन्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपोज्योतिरसोमृतं ब्रह्म भूर्भुवस्सवरम् ओम प्राणाय स्वाहा मुह्यतां श्री पार्वती परमेश्वर देवताभ्यो नमः ताम्बूलं समर्पयामि नमस्करोमि कर्पूर नीराजनं दर्शयामि कांताय कांताय कामितार्थप्रदायिने श्रीगिरीशाय देवाय मल्लिनाथाय मंगलम मंगलम कौशलेन्द्राय महनी गुणात्मने चक्रवर्ती जनजा सार्वभौमाय मंगलम मंगलाशासन प्रेमदाचार्य पुरोगमे सर्वैश्च पूर्वैराचार्ये सकृदायास्तु मंगलम नीराजनानंतर शुद्ध आचमनीयं समर्पयामि नमस्कार स्वमे वेदं पुरुषस्तद्विस्समुपजेवति पत्यशोक्षर परमेश्वरात् समर्पयामि नमस्करोमि चत्रं धारयामि चामरं वीचामि नृत्यन्तस्यामि नमस्तोपचाराणि समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं यत्पूजितं मया देवा परिपूर्णं ततस्तुते यानि कानि च पापानि जन्मान्तरुणास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो परमेश्वर वरसा शिरसा कालेश्वर स्वामी देवताभ्यो नमः साष्टांग नमस्कारं समर्पयामि नमस्करोमि सहना भवतु अहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ओम